अथ षष्ठोऽध्यायः। राजोवाच न नूनं भगव आत्मारामाणां योगसमीरितज्ञानावभर्जितकर्मबीजानाम् ऐश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं, किन्तु इह वा एकेन मनसोद्धा विश्रम्भमनवस्थानस्य शठकिरातैव सङ्गच्छन्ते। तथा चोक्तम् न कुर्यात् कर्हिचित् सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भाच्चिराच्चीर्णं च स्कन्दतप ऐश्वरं नित्यं ददाति कामस्य छिद्रं तमनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चली कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः। अथैवमखिललोकपालललामोऽपि विलक्षणैर्जडवदवधूतवेषभाषाचरितैरविलक्षितभगवत्प्रभावो योगिनां साम्परायविधिमनुशिक्षयन् स्वकलेवरं जिहासुरात्मन्यात्मानमसंव्यवहितमनर्थान्तरभावेनान्वीक्षमाण उपरतानुवृत्तिरुपरराम। तस्य हवा एवं मुक्तलिङ्गस्य भगवत ऋषभस्य योगमायावासनया देह इमां जगतिम् अभिमानाभासेन संक्रममाणः कुङ्कवेङ्ककुटकान् दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः कुटकाचलोपवन आस्य कृताश्मकवल उन्माद इव मुक्तमूर्धजो असंवीत एव विचचार। अथ समीरवेगविधुतवेणुविकर्षण जातोग्रदावानलस्तद्वनम् आलेलिहानः सह तेन ददाह। यस्य किलानुचरितमुपाकर्ण्य कुङ्कवेङ्ककुटकानां राजार्हन्नामोपशिक्ष्य कलावधर्म उत्कृष्यमाणे भवितव्येन विमोहितः स्वधर्मपथमकुतो भयमपहाय कुपथपाखण्डमसमञ्जसं निजमनीषया मन्दः सम्प्रवर्तयिष्यते। येन हवावकलौ मनुजापसदा देवमाया मोहिताः स्वविधिनियोगशौचचारित्रविहीना देवहेलनानि अपव्रतानि निज निजेच्छया गृह्णाना अस्नानानाचमना शौचकेशोल्लुञ्चनादीनि कलिना धर्मबहुलेनोपहत धियो ब्रह्म ब्राह्मण यज्ञपुरुषलोकविदूषकाः प्रायेण भविष्यन्ति। ते च ह्यर्वाक्तनया निजलोकयात्रयान्धपरम्परया श्वस्तास्तमस्यन्धे स्वयमेव प्रपतिष्यन्ति। अयमवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थः। तस्यानुगुणान् श्लोकान् गायन्ति। अहो भुवः सप्त समुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यमेतत् गायन्ति यत्रत्य जना मुरारेः कर्माणि भद्राण्यवतारवन्ति। अहो नुवंशो यशसावदातः प्रयव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषस्य आद्यः चचार धर्मं यदकर्म हेतुं कोन्वस्य काष्ठामपरोऽनुगच्छेन्मनोरथेनाप्यभवस्य योगी यो योगमायाः स्पृहयत्युदस्ता ह्यसत्तया येन कृतप्रयत्नाः। इति हस्म सकलवेदलोकदेव ब्राह्मणगवां परमगुरोर्भगवत ऋषभाख्यस्य विशुद्धाचरितमीरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलायनम् इदमनुश्रद्धयोपचितयानुशृणोत्याश्रावयति वावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरनयोरपि समनुवर्तते। यस्यामेव कवय आत्मानम् अविरतं विविधवृजिन संसार परितापोपतप्यमानमनुसवनं स्नापयन्तस्तयैव परया निर्वृत्या ह्यपवर्गमात्यन्तिकं परमपुरुषार्थमपि स्वयमासादितं नो एवाद्रियन्ते भगवदीयत्वेनैव परिसमाप्त सर्वार्थाः। राजन्पतिर्गुरुरलं भवतां यदूनां दैवं प्रियः कुलपतिः क्वच किङ्करो वः अस्त्वेवमङ्ग भगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित् स्मन भक्तियोगम् नित्यानुभूत निजलाभ निवृत्त तृष्णः श्रेयस्य तद्रचनया चिरसुप्तबुद्धेः लोकस्य यः करुणया भयमात्मलोकमाख्यान् नमो भगवते ऋषभाय तस्मै। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ऋषभदेवानुचरिते षष्ठोऽध्यायः।